सर्वेभ्यो नमस्कारः। अद्यतन कथायाः नाम कोण्डदेवस्य नियमपालनम्। दादाजी कोण्डदेवः शिवराजस्य मंत्री गुरुश्च, एषः अतीव न्यायनिष्ठः पुरुषः, स्वविषये अतीव कठोरः, किन्तु अन्येषां विषये अतीव मृदुः। एकदा कोण्डदेवः राजोद्यानं प्रति गच्छति स्म, तत्र सर्वे वृक्षाः अपि फलभारिताः आसन्। स्वराज्य विषये चिन्तयन् कोण्डदेवः अजानन् एव एकं फलं स्वीकृतवान्, खादितुम् उद्युक्तः च। तत्क्षणे एव तस्य विवेकः जागरितः। सः चिन्तितवान्, किम् अहं दण्डार्हः इति। ततः सः राजसभां गतवान्। राजसभायां राजा, सर्वे मन्त्रिणश्च आसन्। तत्र कोण्डदेवः पृष्टवान्, राजन्, कश्चित् अनुमतिं विना राजसम्पदः उपयोगं करोति चेत् तस्य किं दण्डनम् इति। तदा तत्र उपस्थितेषु एकः उक्तवान्, तस्य हस्तच्छेदनं करणीयम् इति। अन्यः उक्तवान्, तस्य शिरश्छेदनं करणीयम् इति। अन्ते राजा उक्तवान्, हस्तच्छेदः एव उचितः दण्डः इति। तर्हि मम दक्षिणहस्तं छेदयन्तु इति गाम्भीर्येण उक्तवान् कोण्डदेवः। किमर्थम् इति आश्चर्येण पृष्टवान् राजा। अनुमतिं विना भवतः उद्याने स्थितं फलम् अहं खादितवान् अतः इति उक्तवान् कोण्डदेवः। ततः राजा प्रवृत्तः सर्वं श्रुत्वा उक्तवान्, भवान् अजानन् एव अपराधं कृतवान् किल, तदर्थं दण्डः मास्तु इति। कोण्डदेवः न अङ्गीकृतवान्। सः उक्तवान्, अपराधः अपराधः एव, दण्डः अवश्यं दातव्यः, दण्डः अवश्यं दातव्यः इति। राजा दण्डः मास्तु इत्येव पुनः उक्तवान्। अन्ते कोण्डदेवः, तर्हि अहम् एव आत्मानं दण्डयामि, अद्य आरभ्य अहं दक्षिणहस्तस्य उपयोगं न करोमि इति प्रतिज्ञां कृतवान्। आजीवनं सः तथैव आचरितवान्। कोण्डदेवस्य नियमपालनं कीदृशः कीदृशम् अस्ति, वयमपि सर्वे तादृशनियमपालनं कुर्मः चेत् दोषाः एव न भवन्ति, दोषाः एव न भवन्ति। धन्यवादः। सरल भाषा संस्कृतम्, सरस भाषा संस्कृत।